त्रैगुण्याद्भिन्नरूपं भवति हि ही भुवने हीनमद्योत्तमं यत् ज्ञानं श्रद्धा च कर्ता वसतिरपि सुखं कर्मचाहारभेधाः त्वत्क्षेत्रत्वन्निषेवादितु यदिह पुनस्तत्परं तत्तु सर्वं प्राहुर्नैर्गुण्यविष्टं तदनुभजनतो मंक्षुसिद्धौ भवेयं त्वय्येव न्यस्तचित्तः सुखमयि विचरन् सर्वचेष्टास्त्वदर्थं त्वद्भक्त्यैसेव्यमानानपि चरितचरानाश्रयन् पुण्यदेशान् दसौ विप्रे मृगादिष्वपि च सममतिमुच्यमानापमानस्पर्धासूयादिदोष सततमखिभूत संपूजयेत्वां ताो यदु स्फुति नशदम तद्युपास्ति कैकाबोधे विकसति विकसती थन्मयोगम चेयर्म किमपि न भगवस्या प्रणश तस्मा सर्वात्मनेव प्रतिश मम विभो भक्ति मार्गम मनोज्ञं तं चैनं भक्ति योगं दडयि तुमैये दिष्ट्या तत्रापि सेव्यं तव चरणमहो भेषजा एव दुग्धं मार्काण्डेयो हि पूर्वं गणकनिगदितद्वादशाब्दायुरुच्चैः सेवित्वावत्सरं त्वां तव बटनिवहै निवहै मार्काण्डे यश्चिरायु स खलु पुनरपि त्वत्परपुष्पभद्रातीरे पुष्पभद्रातीरे निन्ये तपस्यन् अतुलसुखरतिः षट्तुमन्वन्तराणि देवेन्द्रः सप्तमस्तं योगोष्मप्लुष्यमाणे न तु पुनरशत्कः त्वज्जनं निर्जयेत्कः प्रीत्या नारायणाख्यस्त्वमथनरसकः प्राप्तवानस्य पार्श्वं तुष्ट्यातोयमानः स तु विविधवरैः लोभितो नानुमेने द्रष्टुं मायां त्वदीयं किल पुनरव्रणोद्भक्तितृप्तान्तरात्मा माया दुःखा न विज्ञस्तदपि मृगयते नूनमाश्चर्यहेतोः या ते त्वय्याशु वाताकुलजलदगलत्वयपूर्णातिगूणत् सप्तानो राशिमग्ने जगति सतु जले सम्भ्रमन् वर्षकोटिः दीनः प्रैक्षिष्टदूरे वटदलशयनम् कञ्चिदाश्चर्यबालं त्वामेव श्यामलाङ्गं वदनसरसिजन्यस्तपादाङ्गुलीकं दृष्ट्वा त्वां हृष्टरोमा त्वरितमुपगतः स्प्रष्टु मुनीन्द्रः श्वासेनान्तर्निविष्टः पुनरिह सकलं दृष्टवान्विष्टपौघम् भूयोपी श्वासवाते बैरुपति वीक्षितकटाक्ष मोदादाश्लेषु काम थयि पिहित तनौ स्वाश्रमे प्राग्वदासी गौरिया साधम तदग्रे पुराथ गिय प्रेक्षणा सिद्धाने वास्य स्वयमयमजरा मृत्युतादीन् गतोऽभूत् एवं त्वस्येवयैव स्मररिपुरपि स प्रीयते येन तस्मात् मूर्तित्रय्यात्मकस्त्वं ननु सकलनीयन्तेति सुव्यक्तमासीत् त्रयंशेस्मिन् सत्यलोके विधिहरपुरबिन्मन्दिरान्यूर्ध्वमूर्ध्वं तेभ्यो पूर्ध्वं माया विरहितो मायाविकृतिविरहितो भाति वैकुण्ठलोकः तत्र त्वं कारणाम्भस्यपि पशुपकुले शुद्धसत्त्वैकरूपी सच्चिद्ब्रह्माद्वयात्मा पवनपुरपते पाहि मां सर्वरोगात् पाहि मां सर्वरोगात् पाहि मां सर्वरोगात् नारायण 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 ായണ നാരായണ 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 ശ്രീകൃഷ്ണർപ്പണമസ്തു